शान्तिकरणम् ॐ शन्न इन्द्राग्नि भवतामवोभिः शन्न इन्द्रा वरुणा रातहव्या शनिन्द्रा सोमा सुविताय संयोः शन्न इन्द्रा पूषणा वाजसातो ॐ शन्नो भगा शमुना शंसो अस्तु शन्ना पुरन्धे शमुसन्तु रायः शन्ना सत्यस्य सुयमस्य शंसः शन्नो अर्यमा पुरुजातो अस्तु ॐ शन्नो धाता शमुधत्तानो अस्तु शन्न उरोधि भवतु स्वधाभिः शं रोदसी बृहति शन्नो अत्रि शन्नो देवानां सुहवानि सन्तो ॐ शन्नो अग्निज्योतिरनीको अस्तु शन्नो मित्रावरुणावश्विनाशं शन्ना सुकृतां सुकृतानि सन्तो शन्न इशिरो अभिवातु वातः ॐ शन्नो द्यावा पृथिवी पूर्वहूतौ समन्तरिक्षं दृशेनो अस्तु शन्नवोषधिर्वनिनो भवन्तो शन्नो रजसस्पतिरस्तु जिष्णुः ॐ शन्न इन्द्रो वसुभिर्देवो अस्तु शमादित्येभिर्वरुणः सुशंसः शन्नो रुद्रो रुद्रेभिर्जलाशः शन्नः स्वष्टाज्ञाभिः शृणोतु ॐ शन्ना सोमो भवतु ब्रह्म शन्नः शन्नो ग्रावाणा शमुसन्तु यज्ञाः शन्ना स्वरूणामितयो भवन्तो शन्ना प्रस्वा शम्भस्तु वेदिः ॐ शन्नः सूर्यवुरुचक्षा उदेतो शन्नः शतस्रा प्रदिशो भवन्तो शन्ना पर्वता ध्रुवयो भवन्तो शन्नः सिन्धवा शमुसन्वापः ॐ शन्नो अदितिर्भवतु व्रतेभिः शन्नो भवन्तु मरुता सत्ताः शन्नो विष्णो शमुघोषानो अस्तु शन्नो भवित्रं शम्भस्तु वायुः ॐ शन्नो देवा सविता त्रायमाणः शन्नो भवन्तो शसो विभातिः शन्ना पर्जन्यो भवतु प्रजाभ्यः शन्ना क्षेत्रस्य पतिरस्तु शम्भुः ॐ शन्नो देवा विश्वदेवा भवन्तो शं सरस्वती साधिभिरस्तु शमभिषाच शमुरातिशाचः शन्नो दिव्याः पार्थिवाः शन्नो अप्याः ॐ शन्ना सत्यस्य पतयो भवन्तो शन्नो अर्वन्ता शमुसन्तु गावः शन्नर्भवा सुकृता सुवस्ताः शन्नो भवन्तु पितरो हवेषु ॐ शन्नो अजेकपादेवो अस्तु शन्नो हिर्वज्ञः शं समुद्रः शन्नो अपानपाकेरुरस्तु शन्ना वृष्णिर्भवतु देवगोपा स्वाहा ॐ इन्द्रो विश्वस्य राजते शन्नो अस्तु द्विपदे शं चतुष्पदे स्वाहा ॐ शन्नो वाता भवतां शन्नस्तपतु सूर्यः शन्नः कनिक्रदद्देवावज्जन्योऽभिवर्षतो स्वाहा ॐ महानिशं भवन्तु नः शम्रातेः प्रतिधीयतां शन्न इन्द्राग्नि भवतामवोभिः शन्न इन्द्रा वरुणा रातहव्या शन्न इन्द्रा भूषणा वाजसातो शमिन्द्रा सोमा सुविताय संयोः स्वाहा ॐ शन्नो देवीरभिश्रयावो भवन्तु वीतये संयोरभिश्रवन्तु नः स्वाहा ॐ द्योः शान्तिरन्तरिक्षं शान्ति पृथिवी शान्तिरापः शान्तिरोषधया शान्तिः वनस्पतयः
राम शरदा शतं भूयश्च शरदा शता स्वाहा ॐ यज्जाग्रतो दूरमुदैति दैवं तदु सुप्तस्य तथैवैति दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु ॐ येन कर्माण्यवसो मनीषिणो यज्ञे कृण्वन्ति विदधेषु धीराः यदपूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु ॐ यत्प्रज्ञानमुत चेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान्हृते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु ॐ येनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वं येन यज्ञस्थायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु ॐ यस्मिन् ऋचः सामयजोंषि यस्मिन् प्रतिष्ठिता रथनाभाविवाराः यस्मिन् चित्तं सर्वमोदं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु ॐ सुशारधीरश्वानि वयन्मनुष्यानि नीयतेभिषुभिर्वाजिनैव हृत्प्रतिष्ठं यदगिरं जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु ॐ सनः भवस्व शङ्गवे शंजनाय समर्वते शं राजन्नोषधीभ्यः स्वाहा ॐ अभयं नः प्रदत्यन्तरिक्षमभयं द्यावा पृथिवी उभे मे अभयं पश्चादभयं पुरस्तादुत्तरादधरादभयं नो अस्तु स्वाहा ॐ अभयं मित्रादभयममित्रादभयं जातादभयं परोक्षात् अभयं नक्तमभयं दिवानः सर्वा आशा मम मित्रं भवन्तु स्वाहा इदं शान्तये